तीयापि भवति। तदेव हिमालयं समारभ्य इति श्लोकेपि हिमालयं समारभ्य इत्यादि श्लोकानां साधुत्वम् अवीचीमारभ्य इति भाष्यप्रयोगेनैव वक्तव्यं भवति। तथा च बहिः योगेपि पंचमी भवति इति प्रसंगान्तरे सूत्रेण सूचितं भवति। अपरिबहिरञ्चवः पंचम्याः इति सूत्रं समासप्रकरणे इदं सूत्रं वर्तते। अप परि बहिष् अञ्चु इत्येते शब्दाः पंचम्यन्तेन वा समस्यन्ते इति सूत्रार्थः। तेन ज्ञायते बहिः योगे पंचमी भवति इति तेन सूत्रेण प्रसंगात् ज्ञाप्यते बहिर्योगे पंचमी भवति इति। यतः वनात् बहिः बहिर्वनम् इति समस्यते। कथम् अपपरिबहिरञ्चवः पंचम्याः इति उक्तं। पंचम्याः इत्युक्तत्वात् वनात् बहिः ग्रामात् बहिः बहिर्ग्रामं वनात् बहिः बहिर्वनम् इति तेन सूत्रेण इदं ज्ञाप्यते बहिः योगेपि पंचमी भवति इति। बहिर्योगेपि पंचमी भवति इति। क्वचित् बहिर्योगे षष्ठी अपि श्रूयते। बहिर्योगे षष्ठी अपि श्रूयते। यथा करस्य करभो बहिः इति। षष्ठी अत्र ज्ञापकसिद्धं न सर्वत्र इति परिभाषाम् आश्रित्य अत्र कथञ्चित् साधनीयं। यद्यपि बहिर्योगे पंचमी इति ज्ञापकेन सिद्धम्, अपपरिबहिरञ्चवः पंचम्याः इति ज्ञापकात् सिद्धं बहिर्योगे पंचमी इति। अतः ज्ञापकसिद्धं न सर्वत्र इति परिभाषाम् अवलम्ब्य अत्र कथञ्चित् साधनीयं करस्य करभो बहिः इत्यादि बहिर्योगे षष्ठीप्रयोगाः अपि अत्र साधयितुं शक्यन्ते अस्माभिः। एवञ्च शनैः शनैः गच्छति आलस्यात् आलस्येन वा। शनैः शनैः गच्छति आलस्यात् आलस्येन वा। अत्र कथं विकल्पः? विभाषा गुणो अस्त्रियाम् इति सूत्रं। गुणे अस्त्रियां, विभाषा गुणे अस्त्रियाम् इति सूत्रं। गुणे हेतौ पंचमी वा स्यात् न तु स्त्रियाम्। गुणे हेतौ पंचमी वा स्यात् न तु स्त्रियाम् इति सूत्रार्थः। शनैः शनैः गच्छति आलस्यात् आलस्य। आलस्यं नाम मनुष्यस्य गुणः। स्त्रियां न वर्तते। आलस्यमिति क्लीबे वर्तते। अस्त्रियाम् अस्ति, आलस्यमिति गुणः वर्तते। तस्मात् गुणे अस्त्रियां विभाषा। तथा च हेतौ इति सूत्रेण तृतीया तु प्राप्यते एव। विभाषा गुणे अस्त्रियाम् इति सूत्रेण विभाषा इति कथनात् अनेन सूत्रेण पंचमी अपि सिद्धा। तेन अत्र आलस्यात् इति पंचमी सिद्धा। तदभावपक्षे हेतौ इति तृतीया तु स्वतः सिद्ध्यति तेन आलस्येन इति। एवञ्च दण्डात् घटः इति वक्तुं शक्यते वा इति प्रश्नः। परन्तु तथा वक्तुं न शक्यते। दण्डात् घटः इति एषः प्रयोगः असाधुः एव। यतः दण्डः न गुणः। यद्यपि अस्त्रियामेव, स्त्री तु न वर्तते, दण्डशब्दः पुंसि एव प्रयुज्यते, परन्तु दण्डः न गुणः वर्तते। तस्मात् दण्डात् घटः इति तु न वक्तव्यमेव, दण्डेन घटः इत्येव वक्तव्यं भवति। एवञ्च
प्रज्ञायाः मुक्तिः इति प्रयोगः साधुः वा इत्युक्ते एषः अपि प्रयोगः असाधुः एव। यतः अस्त्रियाम् इति वर्तते। प्रज्ञा तु गुणः एव, जीवस्य व्यक्तेः गुणः एव प्रज्ञा। गुणे तु भवितुमर्हति, परन्तु अस्त्रियाम् इति निषेधः वर्तते। तस्मात् प्रज्ञायाः मुक्तिः इति तु प्रयोगः असाधुः एव। एवञ्च गुणः अपि स्यात्, स्त्रियां न स्यात्, तदानीम् एव प्रयोगः सम्भवति। आलस्यं गुणः स्त्रियां न वर्तते, तेन आलस्यात् आलस्येन, अन्यत्तु भवितुं नार्हति। दण्डः तावत् न गुणः अस्त्रियां वर्तते, तस्मात् न भवति पञ्चमी। प्रज्ञा तावत् गुणः परन्तु स्त्रियां वर्तते, तस्मात् प्रज्ञायाः मुक्तिः इत्यपि न सिद्ध्यति। प्रसङ्गात् अत्र कश्चन विषयः विचार्यते। कथं तर्हि पर्वतो वह्निमान् धूमात् इति? अत्र पर्वतः वह्निमान् धूमात् इति शिष्टैः आदृतः एषः प्रयोगः। धूमः तु गुणः न वर्तते, अस्त्रियां तु अस्ति, गुणः न वर्तते, तस्मात् धूमात् इति तु पञ्चमी तु भवितुं नार्हति। धूमेन इति हेतौ तृतीया एव स्यात्, परन्तु शिष्टैः आदृतः प्रयोगः दृश्यते, पर्वतः वह्निमान् धूमात् इति। कथम् एषः प्रयोगः साधुः? एवञ्च नास्ति घटः अनुपलब्धेः इत्यपि प्रयोगः शिष्टैः आदृतः दृश्यते। नास्ति घटः अनुपलब्धेः। अनुपलब्धिः गुणः कदाचित् भवतु नाम, परन्तु स्त्रियां वर्तते। उपलब्धिः इति अनुपलब्धिः इति स्त्रियां वर्तते। तर्हि अनुपलब्धेः इति स्त्रियां विद्यमानत्वात् कथं पञ्चमी? धूमात् इति कथं पञ्चमी? धूमः न गुणः इति प्रश्नः। तस्य तु समाधानम् एवं द्रष्टव्यं। विभाषा गुणे अस्त्रियाम् इति सूत्रं, तत्र योगविभागः क्रियते। विभाषा इति एकं सूत्रं, गुणे अस्त्रियाम् इति द्वितीयं सूत्रं। विभाषा इति सूत्रस्य अर्थः एवं क्रियते, विभाषा पञ्चमी भवति इति सूत्रस्य अर्थः क्रियते। गुणे अस्त्रियाम् इति द्वितीयसूत्रे विभाषा इति पञ्चमी इति उभयमपि अनुवर्तते, तथा च पूर्वोक्तः अर्थः सिद्ध्यति। एवं कथञ्चित् योगविभागेन एव पर्वतो वह्निमान् धूमात्, नास्ति घटः अनुपलब्धेः इत्यादि शिष्टप्रयोगाणां साधुत्वं चिन्तनीयम्, उपायान्तरं नास्ति। एवञ्च पृथक् विना नानाभिस्तृतीयान्यतरस्याम् इति वर्तते। पृथक् विना नाना एतैः योगे तृतीया अन्यतरस्यां भवति, विकल्पेन भवति। तर्हि तृतीयापि स्यात्, अन्यतरस्याम् इति कथनेन पञ्चमी अपि स्यात्। पूर्वमेव पृथक् विना नाना अन्यतरस्याम् इत्यनेन द्वितीयापि विहिता वर्तते। तथा च पृथक् विना नानाभिः योगे द्वितीया तृतीया पञ्चमी इति विभक्तित्रयं भवति। तेन कृष्णात् विना नान्या गतिः इत्यादि प्रयोगाः सिद्ध्यन्ति। एवञ्च अन्यदेकं सूत्रमस्ति, दूरान्तिकार्थैः षष्ठ्यन्यतरस्याम् इति।
दूर अन्तिकार्थैः षष्ठी अन्यतरस्याम्। अन्यतरस्याम् इति कथनेन पञ्चमी अपि सिद्ध्यति। दूरान्तिकार्थैः इति कथनात् दूरार्थकानाम् अन्तिकार्थकानां पर्यायानामपि ग्रहणं। दूरान्तिकार्थैः इति अर्थशब्दप्रयोगेन दूरपर्यायस्य अन्तिकपर्यायस्य च ग्रहणम् अत्र कर्तुं शक्यते। तेन ग्रामात् दूरं नगरम् इति ग्रामात् दूरं नगरम् इति ग्रामस्य दूरं नगरम् इत्यपि भवितुम् अर्हति। गृहात् अन्तिकं गोशाला, गृहस्य अन्तिकं गोशाला इति उभयथापि प्रयोगः सिद्ध्यति। षष्ठी अपि सिद्ध्यति एवं पञ्चमी अपि सिद्ध्यति। दूरान्तिकार्थैः षष्ठ्यन्यतरस्याम् इति। तथा च दूरान्तिकार्थेभ्यो द्वितीया। दूरान्तिकार्थेभ्यः शब्देभ्यः द्वितीया स्यात्। पूर्वं तु पञ्चमी तृतीया अपि उक्ता। तथा च दूरान्तिकार्थेभ्यः इति कथनात् दूरार्थकानाम् अन्तिकार्थकानां पर्यायानामपि ग्रहणम्। एतेन दूरान्तिकार्थैः षष्ठी अन्यतरस्याम् इत्यनेन पञ्चमी षष्ठी च विभक्तिः विहिता। अनेन सूत्रेण पुनः विभक्तयः विधीयन्ते। एतेन किं जातं? द्वितीया, पञ्चमी, तृतीया, षष्ठी इति चतस्रः विभक्तयः भवन्ति। दूरशब्दात् अन्तिकशब्दात् च द्वितीया, तृतीया, पञ्चमी, षष्ठी इति चतस्रः विभक्तयः सिद्ध्यन्ति। एवञ्च ग्रामस्य दूरं वनं, ग्रामस्य दूरेण वनं, ग्रामस्य दूरात् वनं, ग्रामस्य दूरे वनम् इति चत्वारः अपि प्रयोगाः साधवः। अपि च ग्रामस्य इति अवशिष्टेषु चतुर्षु अत्र इति सिद्ध्यति। ग्रामात् इति वृक्षात् इत्यपि प्रयोक्तुं शक्यते दूरान्तिकार्थैः षष्ठ्यन्यतरस्याम् इति सूत्रबलात्। एवञ्च ग्रामस्य दूरं वनं, ग्रामात् दूरं वनं, ग्रामस्य दूरेण वनं, ग्रामात् दूरेण वनं, ग्रामस्य दूरात् वनं, ग्रामात् दूरात् वनं, ग्रामस्य दूरे वनं, ग्रामात् दूरे वनम् इति अष्टौ अपि प्रयोगाः साधवः भवन्ति। एवं एते अष्टौ प्रयोगाः एताभ्यां सूत्राभ्यां साधुतां भजन्ते। दूरान्तिकार्थैः षष्ठ्यन्यतरस्यां दूरान्तिकार्थेभ्यो द्वितीया च इति सूत्राभ्याम् एते अष्टौ अपि प्रयोगाः साधुत्वं भजन्ते। अत्र कर्मप्रवचनीय युक्ते यथा द्वितीया विहिता तथा पञ्चमी अपि विधीयते। कर्मप्रवचनीययुक्ते पञ्चम्यां परिभिः इति। आङ् परि इत्येतैः कर्मप्रवचनीयैः योगे अर्थात् पञ्चम्यपाङ् परिभिः, पञ्चमी अप आङ् परि, अप आङ् परि इत्येतैः त्रिभिः कर्मप्रवचनीयैः योगे पञ्चमी अपि स्यात् इति सूत्रार्थः। तेन आङ्ः मर्यादार्थे अभिवित्यर्थे च द्वौ अर्थौ। मर्यादा अभिवितिश्चेति द्वौ अर्थौ आङ्ः। तादृशार्थकेन आङ्ः योगे एव पञ्चमी भवति। मर्यादा नाम तेन विना, अभिविति नाम तेन सह। मर्यादा नाम तेन विना, अभिवितिः नाम तेन सह। अर्थात् आहिमालयात् इत्युक्ते हिमालयम् अभिव्याप्य इत्यप्यर्थः।
हिमालयं त्यक्त्वा ततः पूर्वम् आरभ्य इत्यपि अर्थः। हिमालयम् इत्युक्ते यदि मर्यादा भवति तर्हि हिमालयं त्यक्त्वा हिमालयात् भारतदेशः इत्युक्ते हिमालयं त्यक्त्वा हिमालयं विना भारतदेशः इति। हिमालयात् भारतदेशः इत्युक्ते हिमालयमपि अभिव्याप्य भारतदेशः इति। एवं कर्मप्रवचनीययुक्तेपि पंचमी विभक्तिः भवति इति सूत्रार्थः। तथा च अन्यदेकं सूत्रं वर्तते अन्यारादितरेऽर्थे दिक्शब्द अंजूत्तर पदाजाहि युक्ते इति सूत्रम्। अन्ये आरात् इतर ऋते, अन्ये आरात् इतर ऋते दिक्शब्द अंजूत्तर पदाजाहि युक्ते। एतेषां शब्दानां योगेपि पंचमी भवति। अन्ये इति सूत्रे यत् पदं वर्तते तद् अर्थग्रहणं भवति। तेन अन्यशब्दयोगे तदर्थकशब्दयोगे च, अन्ये तदर्थकशब्दयोगे इति यदुच्यते तर्हि इतरशब्दस्य प्रयोगः नापेक्ष्यते सूत्रे। अन्यारादितरर्थे इतर इति शब्दस्य प्रयोगः नापेक्ष्यते, यतः इतरशब्दस्य अन्यार्थे एव इति चेत् सत्यं, केवलं स्पष्टार्थं प्रपञ्चार्थमेव उक्तमस्ति, अन्यत् किमपि नास्ति। अन्यः भिन्नः इतरः वा कृष्णात्, अन्यः भिन्नः इतरः वा कृष्णात् इति अन्यार्थके। आरात् वनात्, आरात् वनात्, ऋते कृष्णात्। एवञ्च दिशि दृष्टः शब्दः दिक्शब्दः तेन सम्प्रति देशकालवृत्तिना योगेपि भवति। चैत्रात् पूर्वः फाल्गुनः, अवयववाचि योगे तु न तस्य परमां रेडितम् इति निर्देशात् पूर्वं कायस्य अंजूत्तरपदस्य तु दिक्शब्दत्वेपि षष्ठ्यतसर्थ इति षष्ठी बाधितुं पृथग्ग्रहणं, षष्ठीं बाधितुं पृथग्ग्रहणं कृतम्। प्राक् प्रत्यग्वाग्रामात्, एवञ्च आचित्यस्य दक्षिणाग्रामात् पदाजाहि युक्ते आहि इत्यस्य दक्षिणाहि ग्रामात्। अपादाने पंचमी इति सूत्रे कार्तिक्याः प्रभृति भाष्यप्रयोगात् प्रभृत्यर्थयोगेऽपि पंचमी इति तु अस्माभिः विचारितमेव। एवञ्च प्रतिः प्रधिनितिः प्रतिदानयोः इति अन्यत् सूत्रम्। प्रतिनिधि प्रतिदान इत्यर्थयोः एतयोः प्रतिः उक्तसंज्ञकः स्यात्। प्रतिनिधि प्रतिदाने च यस्मात् इत्यपि सूत्रम्। अत्र कर्मप्रवचनीयैः योगे पंचमी प्रद्युम्नः कृष्णात् प्रति इति उदाहरणम्। तिलेभ्यः प्रतियच्छति माषान् इत्यपि उदाहरणम्। तथा च एतेषां योगे या पंचमी विहिता सा उपपदविभक्तिः इति ज्ञायते। अकर्तरि ऋणे पंचमी इति अन्यदेकं सूत्रम्। कर्तृवर्जितं यद् ऋणं हेतुभूतं ततः पंचमी स्यात्। नाम कर्तृवर्जितं यद् ऋणं हेतुभूतं, ऋणं स्यात् तत् कर्तृवर्जितं स्यात् तच्च हेतुभूतं स्यात्। शतात् बद्धः, शतात् बद्धः। अत्र शतं तु ऋणं, बन्धनस्य तदेव हेतुः।
कर्तृवर्जितमपि वर्तते, तस्मात् शतात् बद्धः इति पंचमी। एवञ्च एतावता अपादानसंज्ञा विचारिता। पंचमी च पूर्वं यथा विभागः कृतः तथा कारकपञ्चमी उपपदपञ्चमी इति द्वेधा। कारकपञ्चमी तावत् वृक्षात् पर्णं पतति इत्यादिषु भवति। यथा पापात् जुगुप्सते, अधर्मात् विरमति, धर्मात् प्रमाद्यति, चोरात् बिभेति, शिष्यः उपाध्यायात् अधीते, तन्तुभ्यः पटः भवति इत्यादीनि कारकपञ्चम्याः उदाहरणानि। उपपदपञ्चम्याः उदाहरणानि दृष्टान्यस्माभिः। अर्जुनात् कृष्णः अन्यः, अर्जुनात् कृष्णः इतरः इति उपपदानां योगेपि पंचमी विहिता। यथा कार्तिक्याः प्रभृति, वनात् बहिः, मासात् आरभ्य इत्यादीनि उदाहरणानि उपपदपञ्चम्याः भवन्ति। एवञ्च पंचमी विभक्तिः अपादानसंज्ञायां सत्यां भवति, केषाञ्चन शब्दानां योगेपि भवति इति सिद्धम्। एतावता कर्ता, कर्म, करणं, संप्रदानम्, अपादानम् इति कारकाणि अस्माभिः विचारितानि। स्वतन्त्रः कर्ता इति प्रधानभूतः कर्ता सः यदा क्रियया अभिधीयते तदानीं प्रथमा विभक्तिः भवति, कर्तृसंज्ञकः भवति, तस्मात् प्रथमा विभक्तिः भवति इति दृष्टम्। कर्तुः ईप्सिततमं कर्म इति द्वितीया कर्मसंज्ञा विधीयते, कर्मणि द्वितीया इति कर्मसंज्ञायां सत्यां द्वितीया विभक्तिः विधीयते इति द्वितीया विभक्तिः अपि द्वेधा अस्माभिः विचारिता। साक्षात् कारकद्वितीया, उपपदद्वितीया इति। कर्मप्रवचनीयादि युक्ते उपपदद्वितीया, साक्षात् विधीयमाना कारकद्वितीया इति। ततश्च साधकतमं करणम् इति क्रियायां प्रकृष्टोपकारकं कारकं करणसंज्ञं स्यात् इति तृतीया करणसंज्ञा विहिता, करणसंज्ञायां तृतीया विभक्तिः भवति इति दृष्टमस्माभिः। कर्मणा यम् अभिप्रैति ससंप्रदानम् इति दानकर्मणा यम् अभिप्रैति सः संप्रदानसंज्ञकः भवति, तस्मात् चतुर्थी विभक्तिः भवति इति कारकचतुर्थी, उपपदचतुर्थी च अस्माभिः दृष्टा। नमः स्वस्ति स्वाहा स्वधा अलम वषट् योगाच्च इति पदानां योगे चतुर्थी विभक्तिः भवति इत्यपि दृष्टा। ततश्च अपादाने पंचमी इति वृक्षात् पर्णं पतति इत्यादिषु कारकपञ्चमी, एवं अन्यः कृष्णात्, अर्जुनः इत्यादि प्रयोगाः उपपदपञ्चम्याः उदाहरणत्वेन च अस्माभिः विचारिताः। एतावता अस्माभिः कर्ता, कर्म, करणं, संप्रदानम्, अपादानम् इति पञ्चकारकाणि विचारितानि।